वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेभ्यः सर्वाभ्यः स्वागतं सुस्वागतं च व्याहरामि। अहं प्रोफेसर किशोर चंद्र पाढ़ी। इदं प्रथमं पत्रं ग्रंथनाम लघुशब्देन्दुशेखरः। प्रकरणं भवति संज्ञा प्रकरणम्। अद्य आलोच्य सूत्रं हलन्त्यम्। भवन्तः जानन्ति सिद्धान्तकौमुद्यां हलन्त्यम् इति सूत्रद्वयम् अस्ति। प्रथमसूत्रस्य व्याख्यानं सम्पन्नं। द्वितीय हलन्त्यं सूत्रस्य व्याख्यानं करिष्यते। अस्य पाठस्य मुख्यांशाः भवन्ति सूत्रार्थः, उपदेशपद अनुवर्तनस्य फलम्, अनुबन्धानां बोधक अनवयवत्वम्, अनुबन्धानां बोधक अवयवत्वम्, अनवयवत्वे दोषप्रदर्शनम्। आदौ उपक्रमः। हलन्त्यम् इति सूत्रं यद्यपि अष्टाध्याय्यां पाणिनिना सकृत एव पठितं, तथापि अनन्याश्रय दोष परिहाराय सिद्धान्तकौमुद्यां वारद्वयं पठितम्। अनन्याश्रय दोष परिहाराय हलन्त्यम् इत्यस्य आवृत्तिः करणीया इति लिखितेन उक्तम्। पाणिनिना एकम् एव अर्थद्वयबोधकं सूत्रमिदं तंत्रेण उपदिष्टम्। आवृत्त्या च बोद्धॄणाम् अर्थबोध भवति। पतंजलिना तु हल् पदे एकशेष निर्देशात् अनन्याश्रय दोष न भवति इति उक्तम्। हल् च हल् इति। तथा च उभयत्र अन्त्यशब्दस्य अन्वये हलन्त्यम् हलन्त्यम् इति सूत्रद्वयं जायते। एवं च हलसूत्रान्त्यं हलरूपान्त्यं च इति बोधो भवति। हल इति सूत्रे अन्त्यम् इति स्यात् इति प्रथमसूत्रस्य अर्थः। तेन हल सूत्रस्थस्य लकारस्य इत्संज्ञा भवति। ततः आदिरन्त्येन सहेता इति सूत्रेण हल संज्ञा सिद्धा। द्वितीय सूत्रस्य अर्थो भवति उपदेशे अन्त्यं हल इति स्यात्। तेन जस् सस् इत्यादिषु अपि सकारादीनाम् इत्संज्ञा प्राप्नोति। तत्र इत्संज्ञा वर्णाय न विभक्तौ तुस्मः इति सूत्रम् आवश्यकम्। इत्थं हलन्त्यम् इति सूत्रं वारद्वयं पठितं लिखितेन। प्रथमसूत्रस्य अर्थो विस्तरेण आलोचितः। अधुना द्वितीय सूत्र विषये चर्चा प्रस्तूयते। अस्य सूत्रस्य अर्थः प्रतिपाद्यते। द्विपदमिदं सूत्रं हल् प्रथमान्तम् अन्त्यम् अपि प्रथमान्तं पदम्। उपदेशे अजनुनासिक इति सूत्रात् उपदेशे पदम् इत् पदं च अनुवर्तते। अत्र हल् पदं नपुंसकलिङ्गे वर्तते। अतः अन्त्यम् इति पदेन साकम् अन्वयो भवति। हल् इति विशेष्यम्, अन्त्यम् इति विशेषणम्। अन्त्यं हल् उद्देश्यम्, इत् विधेयम्। तथा च उपदेशे अन्त्यं हल् इति स्यात् इति सूत्रार्थः सम्पन्नः। न विभक्तौ तुस्माः इति सूत्रारम्भ सामर्थ्यात् हल् पदेन वर्ण समाम्नायस्थ हकारादिलंत समुदाय घटक वर्ण सदृश वर्णानां व्यंजनानां ग्रहणं भवति। अत्र सूत्रे पदद्वयम् अस्ति, किन्तु समासः नास्ति। अधुना समासाभावः विविच्यते। अत्र सूत्रे हल् अन्त्यम् इति पृथक् पदम्। अत्र विशेषणं विशेष्येण बहुलम् इति सूत्रेण समासः प्राप्नोति। परन्तु
अनेन सूत्रेण समासो अन्त्यपद शब्दस्य पूर्व प्रयोगः स्यात्। यतोहि अन्त्य शब्दः यौगिकत्वात् विशेषणम् हलपदं संज्ञावाचकत्वेन विशेष्यम्। अतः समासे विशेषणस्य अन्त्यशब्दस्य पूर्वनिपातः प्रसज्येत। यतः उपसर्जनं पूर्वम् इति सूत्रेण उपसर्जनस्य पूर्वप्रयोगो भवति। एवञ्च प्रथमानिर्दिष्टं समास उपसर्जनम् इति सूत्रेण अन्त्यशब्दस्य विशेषणस्य उपसर्जनसंज्ञा भवति। अतः पाणिनिना अत्र समासो न कृतः। पूर्वनिपातप्रकरणस्य असार्वत्रिकत्वात् नायं दोषः। अतः नागेशः द्वितीयं समाधानं प्रस्तौति कर्मधारययोग्यपदानां समासाभावस्य सूत्रकालशैलीसिद्धत्वात् इति। अर्थात् कर्मधारययोग्यानां पदानां सत्त्वेपि समास अकरणं भवति सूत्रकारस्य पाणिनेः शैली रीति। अतएव हलो अनन्तरः संयोगः इत्यत्र अंतरपदेन साकं हल्पदस्य कर्मधारय समासो न भवति, परन्तु कुत्रचित् अस्य व्यतिक्रमो दृश्यते। यथा निपात एकाजनाम् इत्यत्र अत्र एकपदस्य अच्पदेन साकं कर्मधारय समासं विधाय एकाचिति प्रयोगः कृतः पाणिनिना। एवञ्च अपृक्त एकाल प्रत्यय इति सूत्रेऽपि एकपदस्य अल्पदेन साकं समासो विहितः। अतः अयं प्रयोगवादः नाम कर्मधारयोग्यपदानां सत्त्वेपि समासाभावः भवति सूत्रकारस्य पाणिनेः शैली इति नागेशेन यदुक्तं तत्तु प्रायोगवादः। अद्य अन्त्यत्वं निरूप्यते। सर्वोऽपि हलवर्णो यं कमपि समुदायम् आश्रित्य अन्त्यो भवति, परन्तु अत्र सूत्र उपात अन्त्यपदेन अनुवृत्तेन उपदेशपदेन च संबंधात् अज्ञात स्वस्वरूप ज्ञापक उच्चारण विषय समुदायं प्रति अन्त्य गृह्यते। अर्थात् अज्ञातस्य अपूर्व ज्ञान विषयस्य स्वस्वरूपस्य ज्ञापकं बोधकं यदुच्चारणं तद विषय समुदायस्य अन्त्यो ग्रहणीयः। समुदायस्य ग्रहणात् एव इदमः थमुः इति सूत्रे थमु इत्यत्र ऊकारस्य उच्चारणं चरितार्थम्। थमु इत्यत्र मकारस्य इत्संज्ञायाः परित्राणाय ऊकारस्य उच्चारणं कृतं। यदि ऊकारस्य उच्चारणं न स्यात् तर्हि मकारस्य अन्त्यत्वात् हलन्त्यं सूत्रेण इत्संज्ञा प्राप्नोति। ऊकारस्य लोपानन्तरं यत्किञ्चित् समुदायस्य अन्त्यत्वेन थम् इत्यत्र मकारस्य संज्ञा स्यात्। अतः ऊकारोच्चारणं व्यर्थं स्यात्। समुदायस्य अन्त्यपरत्वे तु मकारो न थमुः इति समुदायस्य अन्त्यः, किन्तु ऊकारः अन्त्यः। अतः मकारस्य संज्ञावारणाय सूत्रे ऊकार उच्चारणं चरितार्थम्। अज्ञात ज्ञापक स्वस्वरूप उच्चारण विषयता यथा समुदाये वर्तते तथैव समुदायस्य अवयवे कथं न स्यात् इति शंका पुनरपि आयाति।
तदुपरि नागेश समाधत्ते यत् समुदाय उपदेश एव सर्वत्र ऋषितात्पर्येण अवयवानां नान्तरीयकतया तेषाम् अज्ञात स्वस्वरूप ज्ञापकत्वाभावात् इति। पाणिनि प्रभृतीनां ऋषीणां सर्वत्र समुदाय उपदेश एव तात्पर्यम् अनवयतां तु नान्तरीयकतया नाम अविनाभावतया व्यापकतया अज्ञात स्वरूप ज्ञापकत्वं नास्ति। अंतरा नाम विना, भवः अंतरीय ग्रहादित्वात् य प्रत्यये अंतरीय शब्दात् स्वार्थे क प्रत्यये अंतरीयकः न अंतरीयकः नान्तरीयकः इति। अवयव उच्चारणं विना समुदाय उच्चारणं न संभवति। अतः अविनाभावत्वात् तेषाम् अवयवानाम् उच्चारणं भवति। तथा च तेषाम् अज्ञात स्वस्वरूप ज्ञापकत्वाभावात् अवयवानाम् इत्संज्ञा न भवति इति आशयः। उपदेशे अजनुनासिक इति सूत्रात् अत्र उपदेश अनुवर्तनस्य किं फलम् इत्यस्मिन् विषये विचारः उपस्थाप्यते। उपदेशः शब्दः आद्योच्चारणार्थकः लक्षणया आद्योच्चारणकालपरः तथा च प्रधानीभूतायां भवनक्रियायाम् उपदेशशब्दस्य अन्वये आद्योच्चारणकाले इत्संज्ञाया भवनम् इति लभ्यते। परन्तु एतादृश अर्थः न संभवति। उच्चारणकालात् प्राक् इत्संज्ञायाः अभिव्यक्ति अभावात् उच्चारणसमये इत्संज्ञा न प्रवर्तते। आदौ वर्णानाम् उपदेशः तदुत्तरकाला इत्संज्ञा इति भाष्ये उक्तम्। अनेन भाष्यवचनेनापि उच्चारणकाले इत्संज्ञायाः अप्रवृत्तिरिति प्रतीयते। अतः विद्यति क्रियायाः अध्याहारं कृत्वा उपदेशकाले विद्यमानं यत् अन्त्यम् इत्यर्थः करणीयः। तेन मनिन् प्रत्यये अन्त्यनकारस्य इकारस्य च इत्संज्ञायाः अनन्तरं पुनः नकारस्य इत्संज्ञा न भवति। एवं च भवनक्रियायाम् अन्वयं परित्यज्य विद्यति क्रियायाम् अन्वये अयुणिति उपदेशकाले इत्संज्ञायाः अप्रवृत्तौ न दोषः। अयुणित्यादीनां सूत्राणाम् उपदेशकाले हल प्रत्याहारस्य निष्पत्तिः नैव जाता। अतः तत्र इत्संज्ञा न प्रवर्तते। तथा च यदा यत्र च इत्संज्ञायाः प्राप्तिः तदानीं तत्र इत्संज्ञा विधेया। उपदेशकाले अन्त्यस्य विद्यमानत्वम् आवश्यकं न तु इत्संज्ञायाः भवनम् इति नागेशस्य आशयः। अन्यत्र अंतरंगत्वात् उच्चारण अव्यवहितोत्तरमेव इत्संज्ञा विधीयते। अनुबंध रहित पदार्थोपस्थितिः इति विषये विचारः करिष्यते। लक्ष्ये अनुबंध रहितः पदार्थः उपतिष्ठते। अनुबंध विनिर्मुक्तस्य एव पदार्थस्य उपस्थितिः स्यात् इति अर्थे नाज्झलौ इति सूत्रस्थं भाष्यं प्रमाणम्। अत्र सूत्रे भाष्ये उपदेशोत्तरकाला इत्संज्ञा इति उक्तम्। यथा ढसि धुट् इति सूत्रेण धुडागमो भवति। लक्ष्ये सट् युक्तसन्तः इत्यत्र अनुबन्धरहितस्य ध इत्यस्य उपस्थितिर्भवति। यदि
अनुबंधरहितस्य एव बोधकस्य बुद्ध्य उपस्थापकत्वेन अर्थवत्वात् सानुबंधकस्य अर्थवत्वं नास्ति। तर्हि धुडादि शब्देभ्यः अर्थवत्व अभावात् प्रातिपदिकत्वं नास्ति। प्रातिपदिकत्व अभावात् कथं विभक्तिरुत्पत्तिः इति शंका जायते। वस्तुतः डहसि धुट् इति सूत्रे अनुबंध सहितत्वात् विभक्तिः उत्पद्यते। यतः सानुबंध पदेनैव अनुबंध रहितस्य अर्थस्य ज्ञानं जायते। अतः सानुबंधकस्य एव बोधकत्वं स्वीक्रियते। तस्य अर्थवत्वात् प्रातिपदिक संज्ञा भवति। ततः विभक्तिः उत्पद्यते। यत्र इत्संज्ञा तत्र किमपि फलं नास्ति। अतः लक्ष्यस्य फलसत्वात् तत्रैव इत्व प्रयुक्तं कार्यं भविष्यति। वैयाकरणे चित्स्वरस्य अभावः इत्यस्मिन् विषये विचारः करिष्यते। वैयाकरणः इति प्रयोगे न युवाभ्यां पदान्ताभ्याम् इति सूत्रेण ऐजागमो विधीयते। ततः ऐचः चित्वं बुद्धे ऐकारे आरोप्य चितः इति सूत्रेण अन्तोदात्तत्वं प्राप्नोति। परन्तु अन्तोदात्तस्वरः कथं न भवति इति शंका। वस्तुतः ऐचः चकारस्य इस्संज्ञक सदृश्यत्वेपि इस्संज्ञकत्वाभावात् चित्स्वरो न भवति। अयौचिति वर्ण समाम्नाय सूत्र विहितस्य ऐचः चकारस्य इस्संज्ञकत्व अनभ्युपगमात् इत्यर्थः। चकारस्यापि इत्व स्वीकारेपि न दोषः। तत्र इत्संज्ञा कार्यस्य लक्ष्ये अनारोपात् दोषः नास्ति। अनुबंधरहितस्य स्वीकारे न विभक्तौ सूत्रस्य वैयर्थ्यशंका एवं तस्याः समाधानम् उपस्थाप्यते। लक्ष्ये अनुबंध विनिर्मुक्तस्य पदार्थस्य उपस्थिति स्वीकारे जसादि विभक्तिस्थस्य सकारादि रहितस्य अकार मात्रस्य उपस्थितौ तस्यैव अकारस्य विभक्ति संज्ञा स्यात्। एवंच न विभक्तौ तुस्माः इति सूत्रं व्यर्थं स्यात् इति शंका उदेति। न विभक्तौ सूत्रस्य प्रवृत्तेः प्रागेव सकारादीनाम् अपोहारो भवति इति शंका। तस्याः समाधानं भवति सूत्रान्तर्गतानां विभक्ति संज्ञा भवति। तत्रैव इत्संज्ञा निषेध सूत्रं प्रवर्तते। अतः सूत्रमिदं न व्यर्थम्। अनुबंधरहितस्य पदार्थस्य उपस्थिति स्वीकारे भाष्य प्रमाणं विविच्यते। इदमः इस् इत्यादौ ईशादेशस्य अणुत्वात् सवर्णस्य ग्रहणं प्राप्नोति किम् इति आशंक्य अप्रत्ययः इत्यनेन सवर्णग्रहणं वारितं भाष्ये। अनुबंध विनिर्मुक्त पदार्थस्य उपस्थिति अभावे सकार विशिष्टस्य ईकारस्य अणुरूपत्व अभावात् एव सवर्णग्रहणस्य प्रसक्तिरेव नास्ति। अतः तद्वारण उपाय प्रदर्शनं व्यर्थं स्यात्। अनुबंधरहितस्य पदार्थस्य उपस्थितौ तु ईकारमात्रस्य उपस्थितिः भवति। तस्य च ईकारस्य अणुत्वात् भाष्यकारस्य शंका
समाधानं च उभयं युक्तम् अनुबन्धरहितस्य पदार्थस्य उपस्थितौ भाष्य विरोधः स्यात् इति शंका। अनेकाल सिद्ध सर्वस्य इति सूत्रे सिद्ध ग्रहणं न कर्तव्यम्। ईसादेयादेशानाम् अनेकाल्त्वम् आदाय एव सर्वादेशत्वं सिद्ध्येत् इति भाष्ये उक्तम्। यदि अनुबन्धरहितानाम् आदेशानाम् उपस्थितिरिति स्वीक्रियते तर्हि अनेकालत्वम् आश्रित्य सर्वादेशत्व प्रतिपादनं भाष्यकारस्य असंगतं स्यात्। ईसित्यस्य सकारस्य इत्संज्ञायाम् ईकारो वर्तते न च अनेकाल, अतः भाष्यवचनं विरुध्यते इति शंका आगच्छति। अत्र समाधानम् उपस्थाप्यते। तस्य इत्संज्ञक सकारकरणात् भूतपूर्व अनेकालत्वम् आदाय सर्वादेशत्वम् इति अर्थः इति तद्विरोधः न इति नागेशेन समाहितम्। ईसित्यत्र सकार उच्चारण सामर्थ्यात् ईकारे अनेकाल्त्वस्य आरोपात् अनेकाल्त्वेन सर्वादेशत्वं सिद्ध्यति। अतः भाष्य विरोधः न स्यात्। अथवा सांप्रतिकाभावे भूतपूर्वगतिः इति न्यायेन भूतपूर्व अनेकालत्वम् आदाय सर्वादेशत्वं सुपपन्नम् अनुबन्धानां बोधक अनवयत्वम् इति विषये विचारः उपस्थाप्यते। अनुबन्धाः इत्संज्ञायोग्याः। अनुबन्ध विषये अवयवत्व अनवयवत्वयोः संदेहे अनुबन्धानां बोधक अनवयवत्वं केचित् वदन्ति। अनुबन्धाः बोधक अनवयवाः एवेति एकः पक्षः। एवं हि दृश्यते यो हि अवयवो भवति स कदाचित् अवयविनी उपलभ्यते। अवयवाः कस्मिंश्चित् काले बोधके उपलभ्यन्ते एव। यथा अवयविनः वृक्षस्य अवयवाः शाखाः कदाचित् छेदनात् प्राक् अवयविनी वृक्षे नूनम् उपलभ्यन्ते। अनुबन्धास्तु नकारादयो न बोधक अवयवाः। यदि ते अवयवाः स्युः तर्हि बोध्ये अपि उपलभ्येरन्। यथा सन प्रत्ययस्य सकारः, किन्तु सनः नकारः सनबोध्ये सशब्दे कदाचित् नोपलभ्यते। तस्मात् अनुबन्धाः बोधक अनवयवाः इति निश्चीयन्ते। अनुबन्धाः बोधक अनवयवाः बोध्य अवयवत्वेन उपलब्धि विषयत्व अभावात् इति अनुमानाकारः भवति। अनुबन्धानाम् अनवयवत्वेन तेषामित्संज्ञा न स्यात् इति शंका उपस्थाप्यते। अनेकान्तः अनुबन्धाः इति पक्षे सन जस् प्रभृतीनां नकार जकारादिषु अनुबन्धत्वमेव नास्ति। यतोहि इत्संज्ञकाः अनुबन्धाः तत्र च इत्संज्ञैव न प्राप्नोति। सनः नकारस्य अन्त्यत्व अभावात् हलन्त्यम् इति सूत्रेण इत्संज्ञा न प्राप्नोति। यशः जकारस्य आदित्वभावात् चुटु इति सूत्रस्य प्रवृत्तिर्न भवति।
यस्मात् पूर्वमस्ति परम नास्ति तादृश अवयवः अन्त्यः। यस्मात् परमस्ति पूर्वम नास्ति तादृश अवयवः आदिः। अनुबन्धानाम् अनवयवत्वपक्षे आदित्वम् अन्त्यत्वं च नास्ति। अत्र समाधानं क्रियते। हलन्त्यं सूत्रे अन्त्यशब्दो लक्षणया परसमीपस्य बोधकः एवं च चुटु इत्यादौ आदिशब्दः पूर्वसमीपस्य बोधकः तेन नकारजकारादीनाम् अनुबन्धानाम् अनवयत्वेपि परसमीपतया पूर्वसमीपतया च इस संज्ञा सुलभा। अनवयत्व पक्षे अनेकालसित सूत्रे समासो न स्यात् इति शंका उपस्थाप्यते। अनुबन्धानाम् अनवयत्व पक्षे अनेकालसित सर्वस्य इति सूत्रे सित् पदे बहुव्रीहि समासो न स्यात् यतः सकार इत् अवयवो यस्य इति विग्रहो न संभवति। सकारस्य अनवयवत्वाभावात् सकारः इत् यस्य सामीप्यस्य षष्ट्यर्थत्वं स्वीकरिष्यते तर्हि ब्राह्मणकम्बलः इत्यत्र ब्राह्मण समीपवर्ती अन्यदीयः कम्बलः इति प्रतीयते। एवं च चित्रा गावो यस्य इति विग्रहे निष्पन्नात् चित्रगुशब्दात् चित्र नवीनां समीपवर्ती वृक्षादिः प्रतीयते। वस्तुतः तथा न प्रतीयते किंतु ब्राह्मण स्वामिकः कम्बलः चित्रगोस्वामी गोपालः इति क्रमशो बोधो भवति इति अनुबन्धानाम् अनवयवत्वं न युक्तम् अत्र समाधानं क्रियते। वस्तुतः समीपे अवयवत्वारोपेण अवयवत्वं षष्ट्यर्थत्वम् आश्रित्य बहुव्रीहि समासः उपपादनीयः। एवं च सकारे सामीप्यमूलकम् अवयवत्वम् आरोप्य सकारः इत् अवयवो यस्य इति बहुव्रीहि समासो विधेयः। एवं च सर्वत्र समीपे अवयवत्वस्य आरोपेण अन्त्यत्वम् आदित्वं च उपपादनीयम्। अनवयवत्व पक्षे डानलादौ सर्वादेशत्व सिद्धि प्रकारः विवेच्यते। अनेकान्तः अनुबन्धः इति पक्षे डानलादौ इषादौ च अनेकालत्वाभावात् सर्वादेशत्वं न सिद्ध्येति इति शंका। यतोहि डकारादीन् अनुबन्धान् आश्रित्य तेषाम् अनेकालत्वं भवति। वस्तुतः अत्रापि सामीप्ये अवयवत्वम् आरोप्य डकारः ईत् अवयवो यस्य इति डिदादिषु पदेषु बहुव्रीहि स्वीक्रियते। अतो डकारादौ आरोपित अवयवत्वम् आदाय तेषाम् अपि अनेकालत्वम् उपपद्यते। अनुबन्धानाम् अनवयवत्वे प्रमाणम् उपस्थाप्यते। उपदेशे अजनुनासिक इति सूत्रस्थम् उपदेशग्रहणम् अनुबन्धानाम् अनवयवत्वे प्रमाणम्। अभ्र आ अटित इत्यत्र आदितश्च इति सूत्रेण ईट् प्रतिषेधाभावो भवति उपदेशग्रहणस्य प्रयोजनम्। अत्र सूत्रे यदि उपदेशग्रहणं न क्रियेत तदा आद्योच्चारणस्य अविषयस्यापि
अनुनासिकस्य अचः इति संज्ञा स्यात्। तथा च अभ्रो आ अटितः इत्यत्र आङ्गनुनासिकश्छन्दसि इति सूत्रेण आङ्गः अनुनासिकत्वविधाने अनुनासिक अच्त्वात् इति संज्ञा स्यात्। तथा सति अट धातुः आदित् स्यात्। एवं च आदितश्च इति सूत्रेण इट् प्रतिषेधः स्यात्। अत्र आदित् पदेन यस्य समीपे आकारः इत्संज्ञकः अथवा सामीप्यमूलक आरोपित अवयवः गृह्यते। आ अटितः इत्यत्र अट धातु समीपे आ इत्यस्य इत्संज्ञकत्वात् अट धातुः आदित् भवति। अतः सूत्रे उपदेशपदम् उच्चारितम्। कृते च उपदेशग्रहणे आकारस्य उपदेशत्वं नास्ति। एवं च उपदेशाभावात् संज्ञा न भवति। तेन इट् प्रतिषेधो न प्रसज्येत। इत्थम् अनुबन्धानाम् अनवयवत्वपक्षे उपदेशग्रहणं सार्थकम्। अनुबन्धानाम् अवयवत्वपक्षे उपदेशग्रहणं व्यर्थम्। यतो हि अत्र पक्षे आदितीत्यस्य आकारः इत् अवयवजस्य इत्यर्थः स्यात्। तथा सति आकारस्य इत्संज्ञायाम् अपि इट् प्रतिषेधो न प्राप्नोति। यतः अकारो अट धातुः अवयवः नास्ति। अनुबन्धानां बोधक अवयवत्वम् इति पक्षः उपस्थाप्यते। एकान्तः अनुबन्धः इति अपरः पक्षः। अनुबन्धाः बोधक अवयवाः एव। यो हि अनवयवः स तत्र च अन्यत्र च एकजातीय संबंधेन उपलभ्यते। यथा गृहस्य अनवयवः काकः स संयोग संबंधेन गृहे वृक्षे च समुपलभ्यते। यश्च अवयवः स एकजातीय संबंधेन तत्रैव उपलभ्यते। यथा वृक्षस्य अवयवः शाखा। शाखा समवाय संबंधेन वृक्षे एव उपलभ्यते न तो गृहादौ। एवं काकः वृक्षे अवयवो न भवति, परंतु शाखा वृक्षस्य अवयवो भवति। एवं अनुबन्धाः अपि नकारादयः विधेय बोधके गुप्तिज्किद्भ्य सन इति सूत्र घटके सन पदे एव उपलभ्यते नन्यत्र। तस्मात् सनिति सूत्र घटक सन पदे एव उपलभ्यते नन्यत्र। तस्मात् काकादिवत् अनवयवो न भवति, किन्तु तद् वैपरीत्येन बोधक अवयवः स अनुबन्धः। अत्र अभावमुखेन अनुबन्धानाम् अवयवत्वं संसाधितं नागेशेन। अनवयवत्वे दोषप्रदर्शनं क्रियते। अनुबन्धाः अनेकान्तः इति पक्षे ण स क प्रत्ययानां प्रत्ययस्य आद्यवयवत्वभावात् चुटु इत्यादि सूत्रैः इत्संज्ञा न स्यात्। यद्यपि आद्यन्त शब्दयोः लक्षणया परसमीपबोधकत्वे इत्संज्ञा सिद्ध्यति, तथापि लक्षणयाः स्वीकारे एव दोषः स्यात्। अनवयवत्वे द्वितीयः दोषः अनुबन्धानाम् अवयवत्व स्वीकारे दघ्नचः चकारस्य वैयर्थ्यं स्यात्। यतः अत्र पक्षे चित् इत्यस्य चकार इत् समीपे यस्य इत्यर्थः स्यात्। तथा सति द्वयस्य चकारस्य दघ्न समीपे विद्यमानत्वात् तेनैव चकारेण
दघ्न प्रत्ययस्यापि चित्वं सिद्ध्यति। अतः दघ्न च ग्रहणं नावश्यकम्। तथा च प्रमाणे द्वयसच दघ्नच इति सूत्रे द्वयसचः चकारेण कार्ये सिद्धे दघ्नचः चकार उपादानं व्यर्थं स्यात्। अतः अनवयवत्व पक्षो न युक्तः। अवयव पक्षे तु चित् इत्यस्य चकारः इत् यस्य अवयवः इत्यर्थः स्यात्। तेन द्वयसच चकारस्य दघ्नस्य अवयवत्वं नास्ति। अतः चित्वार्थं दघ्नचः चकारः सफलो भवति। अनुबन्धानाम् अवयवत्वातेव भूयक्षण कठच इति सूत्रेण विहिते क प्रत्यये क्षणः णकारस्य पूर्व समीपे वृत्तितया णित्व प्रयुक्ता वृद्धिः कस्य प्रत्ययस्य सत्वे न भवति। अतः ऋष्यकम् इत्यादौ वृद्धिः न जाता। तस्य लोपः इति सूत्रे भाष्ये अनुबन्धः एकान्तः इति न्याज्यम् इति उक्तम्। उपदेश अजनुनासिक इति सूत्रे उपदेश ग्रहणं स्वष्टार्थमेवेति भाष्य सिद्धान्तः। किंच संज्ञतः इत्यादौ अनुबन्ध विशिष्टात् विभक्ति दर्शनेन बुद्ध्य अवयवत्वं निश्चितम् एव इति नागेशः प्रतिपादयति। अनुबन्ध स्थले वाक्यार्थबोधः विविच्यते। सर्वत्र अनुबन्ध निर्देश गुप्तिज किद्भ्य सन इति विधिसूत्रेषु नकार इत्संज्ञकः शो भवति इत्यादि क्रमेण बोधः भवति। अनुवादे अर्थात यत्र क सनादि प्रत्ययम् अनुद्य कार्यान्तरं विधीयते यथा संज्ञतः इत्यनेन सनि परे अकारस्य ईकारो विधीयते इत्यादि क्रमेण वाक्यार्थबोधः स्यात्। कत् कवतु निष्ठा इति सूत्रे भाष्ये यद्यपि लुप्यते जानाति असौ सानुबन्धकस्य इयं संज्ञा कृता इति उक्तम्। एतेन अनुबन्धलोपेपि विधिसूत्रे तत्तद् अनुबन्ध उपादानात् तद् उपलक्षिते कार्यं भवति इति प्रतीयते। एतादृशबोध स्वीकारातेव आटश्च इत्यादेः असंगतिः नास्ति। कुमार्य इत्यत्र आणनद्यः इत्यत्र आटश्च इत्यत्र आटोः अनुवृत्त्या आटः परस्य अचो वृद्धि विधीयते। अत्र लक्ष्ये अनुबन्धरहितस्य उपस्थितौ आटः अभावात् वृद्धि न प्राप्नोति। यत्र आणनद्यः सूत्रे आट श्रूयते तत्र आट परो अच नास्ति, तत्र वृद्धि निश्यते। यत्र लक्ष्ये वृद्धि इष्यते तत्र अनुबन्धरहितः आ इति वर्तते। अतः आटश्च इति सूत्रस्य फलाभावात् सूत्रं व्यर्थं स्यात्। परन्तु टकार संज्ञकस्य आकारस्य वृद्धि इत्यर्थ स्वीकारे तु सर्वत्र लक्ष्ये टकार उपलक्षितस्य आकारस्य विद्यमानत्वात् सूत्रं प्रवर्तते। अतः सूत्रव्यर्थ शंकां नोदेति। हलन्त्यं सूत्रे अन्त्यग्रहणस्य प्रयोजनं विवेच्यते। हलन्त्यं सूत्रे अन्त्यग्रहणं किमर्थम् इति जिज्ञासायां वाचालः इति उत्तरितं नागेशेन। यदि सूत्रे अन्त्यग्रहणं न क्रियेत तर्हि हलमात्रस्य इत्संज्ञा विधाने मध्यगतस्यापि हलः इत्संज्ञा प्राप्नोति। यथा आलच आटचौ बहुभाषिणी इति सूत्रेण आलच प्रत्यय वाचाल शब्दे निष्पन्ने आलच प्रत्यय घटक लकारस्यापि त्वं स्यात्। अतः तद्वारणाय सूत्रे अन्त्यपदमुपात्तम्। आलच इत्यत्र लकारस्य अन्त्यत्वाभावात् इस संज्ञा न भवति।
हलन्त्यं सूत्रे हलग्रहणस्य प्रयोजनं जीर्णोति जीर्णोति इत्यादौ धातोः अन्त्यस्य इत्वाभावः भवति। सूत्रे हलग्रहणस्य प्रयोजनं। यदि सूत्रे हलग्रहणं न क्रियेत तर्हि यस्य कस्यापि अन्त्यस्य संज्ञा स्यात्। तथा च चिरिधातु घटकस्य ईकारस्य संज्ञा स्यात्। तेन इदितो नुम् धातुः इति नुमापत्तिः स्यात्। अतः हलग्रहणं सूत्रे कृतम्। इत्थं द्वितीय हलन्त्यं सूत्रस्य व्याख्यानं संपन्नम्। अधुना पाठ्यांश संग्रह उपस्थाप्यते। हलन्त्यम् इति संज्ञासूत्रम्। अनेन सूत्रेण संज्ञा विधीयते। द्विपदमिदं सूत्रं हल अन्त्यम् इति पृथक् पदम्। यदि कर्मधारय समासः स्यात् तदा अन्त्यशब्दस्य पूर्वप्रयोगः भवेत्। कर्मधारयोग्यपदानां समासाभावो भवति सूत्रकारस्य पाणिनेः शैली। उपदेशकाले विद्यमानं यदन्त्यं तस्य संज्ञा स्यात् इति सूत्रार्थः। लक्ष्ये अनुबन्धरहितः पदार्थः उपतिष्ठते। सानुबन्धपदेनैव अनुबन्धरहितस्य अर्थस्य ज्ञानं भवति। अनुबन्धानां बोधक अनवयवत्वम् इति एकः पक्षः। अनुबन्धानां बोधक अवयवत्वम् इति अपरः पक्षः। अनुबन्धः बोधक अवयवः इति पक्षः भाष्यसम्मतः।